तन्वीं तपनससि वैश्वानरमयीं निषण्णां षण्णाम् अभ्युपरि कमलानां तव कलां महापद्माडव्यां हृदितमलमायेन मनसा मखान्तः पश्यन्तो ददति परमाह्लाद लहरी भवानि त्वं दासे मयि विधर दृष्टिं स करुणाम् इति स्तोतुं वाच कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायोज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजित पद त्वया कृत्वा वामो वपुरपरितृप्तेन मनसा शरीराद्धं सम्भो अपरमपि शङ्के हृदमभो यदेतत्त्वरूपं सकलमरुणाभं त्रिनयनौ कुशाभ्यमानं कुटिलससि चोटाल मकुटम् जगत्सूते दाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेत समपि वपुरे च स्थिरयति सदा पूर्वः सर्वं ददितमनुगृह्णादि च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रो गतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव शरणयोर्या विरचिता तदा हि त्वत्पादो गगनमणिपीठस्य निकटे स्थिता हि ते शश्वन् मुकुलितकरोत्तं स मकुट